इमम् विवस्वते योगम् प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुविक्ष्वाकवे ब्रवी एवम् परम्पराप्राप्तम् इमम् राजर्षयो विदुः महता योगो नष्ट पर सवाय मैया योग प्रोक्त पुरातन भक्त मे सखा चेहस्यम ये तदुतम अर्जुन उवाच अपरम भवतो जन्म कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बरू व्यतीतानि जन्मानि धरार्जुन तान्यहम् वेदसर्वाणि न त्वम् वेद्ध परन्तप अर्जोऽपि सन् अरुयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिम् स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य क्ला भारत अभ्युत्थानमधर्मस्य कदात्मानम् सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यं एवम यो वृत्ति तत्वतः पुनर्जन्म नैति मामेति सो वीतराग भयक्रोधामन्मया मां उपाश्रिताः बहुवो ज्ञान तपसा पूताम भावमागताः ये यथा प्रपद्यंते प्रपद्यन्ते तां मम वर्त्मानुवर्तन्ते मनुष्या आतसर्वशः कांशन्तः कर्मणाम् सिद्धिम् यजन्त इह देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यम् मया सृष्टम् गुणकर्मविभागशः तस्य कर्तारमपि माम् विध्यकर्तारमव्ययम् न माम् कर्माणिलिम्पन्ति न मे कर्मफले स्पृहा इति माम् योऽभिजानातिकर्मभिर्न समर्ध्यते एवम् ज्ञात्वा कृतम् कर्म, कर्म पूर्वैरपि मुमुक्षुभिः

अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्य कर्मयः पश्ये अकर्मणि च कर्मयः सबुद्धिमान मनुष्येषु स युक्तः कृत्स्न कर्म कृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः विदग्धर्माणम् तमाहु पण्डितम् बुधा त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव करोति सः निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः केवलम् कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते दतसङ्ग्रस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रम् प्रविलीयते ब्रह्मार्पणम् ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहूतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्म समाधिना दैवमेवापरे यज्ञम् योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञम् यज्ञेनैवोपजूहति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु चुहति शब्दादीन्विषयानन्यग्निषु चुहति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जौह्वतिज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञायोगयज्ञास्तथापरे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रता अपाने जूहति प्राणम् प्राणे पानम् तथा परे प्राणापानगतीरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान्प्राणेषु चूहति सर्वेत्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम् नायम् लोकोऽस्त्य यज्ञस्य कुतोऽन्य पुरुसत्तम एवम् बहुविधायज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवम् ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयाद्यज्ञाज्ञानयज्ञः परन्तप सर्वम् कर्माखिलम् पार्थ ज्ञाने परिसमाप्यते प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानम् ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोऽहम् एवम् यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्षस्यात्मन्यतो मयि अविशेषसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वम् ज्ञानक्लवेनैव वृजिनम् सन्तरिष्यसि यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुते ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्स्वयम् योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावाल्लभते ज्ञानम् तत्परः लब्ध्वा शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धानश्च संशयात्मा विनश्यति नायम् लोकोऽस्ति न परो न सुखम् संशयात्मनः योगसन्न्यस्तकर्माणम् ज्ञानसंशय संशयम् आत्मवन्तम् न कर्माणि निबन्ति धनञ्जय तस्मादज्ञानसम्भूतम् हृत्स्थम् ज्ञानासिनात्मनः श्रित्वैनम् संशयम् योगम् आतिष्ठोतिष्ठभारत हरि ओम् तत्सदिति श्रीमद्भगवद्गीतासूपनिषसु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः श्रीकृष्णार्पणमस्तु हरे नमः हरे नमः